तानि देव सवित दुरितानि परासुवा यद्भद्रं तन्नासुवा ॐ हिरण्यगर्भ समवर्तताग्रे भूतस्य जाता पतिरेकासि सदा धारवृद्धिवीजामुदेमां कस्मै देवाय हविषा विधेम ॐ यात्मदा बलदा यस्य विश्व उपासते वृषिशं यस्य देवाः यस्य छायामृतं यस्य मृत्योः कस्मै देवाय हविषा विधेम ॐ य प्राणदो निमिषतो महित्वैकैद्राजा जगतो बभूव यैषे अस्य द्विपदश्चतुष्पदा कस्मै देवाय हविषा ॐ येन द्यौरुग्रा वृथिवी च दृढा येन स्वस्तभितं येन नाकः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा ॐ प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि भरिता बभूव यत्कामास्ते जुहुमस्तन्नोऽस्तु वयं स्याम पतयोरयीणाम् ॐ स नो बन्धुर्जनिता सविधाता धामानि वेदभुवनानि विश्वा यत्र देवामृतमानशानास्तृतीये धामन्नध्यैरयन्त ॐ अग्नेनय सुपधाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्यस्मज्जुराणमेनो भूयिष्ठान्देन मौक्तिं विधेम।